अनाथबन्धुम्। सिन्धूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादिसुरनायकवृन्दवन्द्यम्। प्रातः स्मरामि गणनाथमनाथबन्धुम् सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादिसुरनायकवृन्दवन्द्यम्। कलाभ्यां चूडालङ्कृतशशिकलाभ्यां निजतपः फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे। शिवाभ्यामस्तौ त्रिभुवनशिवाभ्यां हृदि पुनर्भवाभ्याम् आनन्दस्फुरदनुभवाभ्यां न तिर्यम्। नमस्ते नमस्ते महादेव शम्भो नमस्ते नमस्ते दयापूर्ण सिन्धो नमस्ते नमस्ते प्रसन्नात्मबन्धो नमस्ते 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 महेश। शश्वत् श्रीगिरिमूर्धनि त्रिजगतां रक्षाकृतिं लक्षितां साक्षादक्षय सत्कटाक्षसरणि श्रीमत्सुधावर्षिणीं सौहार्दाङ्कितमस्तकां प्रणमतां निसीमसम्पत्प्रदां सुश्लोकां भ्रमराम्बिकां स्मितमुखीं शम्भो सखीं त्वां नमः। मातः प्रसीद सदया भव भव्यशीले लीलालवाकुलितदैत्यकुलापहारे श्रीचक्रराजनिलये श्रुतिगीतकीर्ते श्रीशैलनाथदयिते तव सुप्रभातम्। शम्भो सुरेन्द्रनुत शङ्करशूलपाणे चन्द्रावतंस शिव शर्वपिनाकपाणे गङ्गाधरक्रतुपते गरुडध्वजाप्त श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। विश्वेश विश्वजनसेवित विश्वमूर्ते विश्वम्भरत्रिपुरभेदन विश्वयोने फालाक्ष भव्यगुणभोगि विभूषणेश श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। कल्याणरूप करुणाकर कालकण्ठ कल्पद्रुमप्रसव पूजित कामदायिन् दुर्नीति दैत्यदळनोद्यत देवदेव श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। गौरी मनोहर गणेश्वर सेविताङ्घ्रे गन्धर्वयक्षसुरकिन्नर गीतकीर्ते गण्डावलम्बि फणिकुण्डलमण्डितास्य श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। नागेन्द्रभूषण निरीहित निर्विकार निर्माय निश्चल निरर्गल नागभेदिन् नारायणी प्रिय नतेष्टद निर्मलात्मन् श्रीपर्वताधिप विभो तव सुप्रभातम्। सृष्टं त्वयैव जगदेतरशेषमीश रक्षाविधिश्च विधिगोचरतावकीनः संहारशक्तिरपि शङ्कर किङ्करीते श्रीशैलशेखर विभो तव सुप्रभातम्। एकस्त्वमेव बहुधा भवभासि लोके निःशङ्कधीर्वृषभकेतनमल्लिनाथ श्रीभ्रामरीप्रयसुखाश्रय लोकनाथ श्रीशैलशेखर विभो तव सुप्रभातम्। पाताळगङ्गजलमज्जन निर्मलाङ्गाः भस्मतिपुण्ड्रसमलङ्कृतपालभागाः गायन्ति देवमुनिभक्तजना भवन्तम् श्रीमल्लिकार्जुन विभो। तव सुप्रभातम्। सारस्वताम्बुयुतभोगवती श्रितायाः ब्रह्मेश विष्णुगिरिचुम्बितकृष्णवेण्याः सोपानमार्गमधिरुह्य भजन्ति भक्ताः श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। श्रीमल्लिकार्जुन महेश्वर सुप्रभात स्तोत्रं पठन्ति भुवि ये मनुजाः प्रभाते ते सर्वसौख्यमनुभूय परान्नवाप्यम् श्रीशाम्भवं पदमवाप्य मुदं लभन्ते। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्टिवन्द्रः सुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। अनघं जनकं जगतां प्रथमं वरदं करशूलधरं सुलभं करुणाम्बुनिधिं कलुषापहरं प्रणमामि महेश्वरमेकमहम्। अमलं कमलोद्भवगीतगुणं शमदं समदासुरनाशकरम् रमणीयरुचिं कमनीयतनुं नमसाम्ब शिवं नतपापहरम्। शिवं शङ्करं बन्धुरं सुन्दरेशं नटेशं गणेशं गिरीशं महेशं दिनेशेन्दुनेत्रं सुगात्रं मृडानि पतिं श्रीगिरीशं हृदा भावयामि। शिवं शङ्करं बन्धुरं सुन्दरेशं नटेशं गणेशं गिरीशं महेशं दिनेशेन्दुनेत्रं सुगात्रं मृडानि पतिं श्रीगिरीशं हृदा भावयामि। नटनोत्कटः करिमदग्राही स्फुरन्नादवाह्लादो नादयुतो महासितवपुः पञ्चेषुणा चादृतः सत्पक्षः सुमनो वनेषु स्वपुनः साक्षान्मदीये मनोराजीवे भ्रमराधिपो विहरतां श्रीशैलवासी विभुः। सोमोत्तं सुरपरिषदामेष जीवातुरीशः पाशच्छेत्ता पदयुगजुहां पुल्लमल्ली विकासः ध्येयो देवः प्रकटितवधूरूपवामात्मभागः श्रीशैलाग्रे कलितवसवतेर्विश्वरक्षाधुरीणः। वीणं पाणौ शिरसि तरुणोल्लासमेणाङ्कखण्डम् पार्श्वे वामे वपुषि तरुणीं दृक्षुकारुण्यलीला भूतिं पाले स्मितमसि मुखे गाङ्गमम्बः कपर्धे बिभ्रत्प्रेम्णा भुवनमखिलं श्रीगिरीशः सपायात्। श्रीशैले स्वर्णशृङ्गे मणिगणरचिते कल्पवृक्षाणि शीते स्वीते सौवर्णरत्नस्फुरितनवगृहे दिव्यपीठे शुभार्हे आसीनः सोमचूडः स करुणनयनः साङ्गसस्मेरवक्त्रः शम्भुः श्रीब्राह्मरीशः प्रकटितविभवो देवता सार्वभौमः। यो योगिवृन्दहृदयाम्भुजराजहंसी मन्दस्मितस्तुतमुखी मधुकैटभग्नी विघ्नान्धकारतटभेदपटीयसी सा मूर्तिः करोतु कुतुकं भ्रमराम्बिकाय। कस्तूरी। कस्तूरीतिलकाञ्चितेन्दुविलसत्प्रोद्भासि फालस्थली कर्पूरद्रवमिश्रचूर्णखपुरा मोदोलसद्वीटिका लोलापाङ्गतरङ्गितैरतिकृपासारैर्नतानन्दिनी श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। राजन्मत्तमराळमन्दगमनां राजीवपत्रेक्षणां राजीवप्रभवादिदेवमकुटैः राजत्पदाम्भोरुहां राजीवायतपत्रमण्डितकुचां राजाधिराजेश्वरीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। श्रीनाथद्रुतपालितत्रिभुवनां श्रीचक्रसञ्चारिणीं गानासक्तमनोज्ञयौवनलसद्गन्धर्वकन्याधृतां दीनानामतिवेलभाग्यजननीं दिव्याम्बरालङ्कृतां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। उभौ दर्वी कुम्भौ मणिकनकसम्भावितगुणौ दधाना पाणिभ्याममृतरसमृष्टान्नकलितौ कलाभ्या कल्याणी कलितसदना श्रीगिरिशिखरस्य सौभ्रामर्यम्बा रचयितुमधिष्ठार्थविभवम्। उभौ दर्वी कुम्भौ मणिकनकसम्भावितगुणौ दधाना पाणिभ्याममृतरसमृष्टान्नकलितौ कलाभ्या कल्याणी कलितसदना श्रीगिरिशिखरस्य सौभ्रामर्यम्बा रचयितुमधिष्ठार्थविभवम्। जय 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 शम्भो जम्भभित्पूर्वदेव प्रणतपदसरोजद्वन्द्वनिर्द्वन्द्वबन्धो जय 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 जन्मस्तेव संहारकार प्रणय सगुणमूर्ते पालयास्मान् प्रपन्नान्। जय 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 शम्भो जम्भभित्पूर्वदेव प्रणतपदसरोजद्वन्द्वनिर्द्वन्द्वबन्धो जय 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 जन्मस्तेव संहारकार प्रणय सगुणमूर्ते पालयास्मान् प्रपन्नान्। मधुमुखं पल्लवपाङ्गरेखम् अखण्डितानन्दकरप्रसादम् विलोकयन् विस्फुरदात्मभावः समेनति श्रीगिरिः सार्वभौमः। कुरङ्गपाणिः करुणावलोकः सुरोत्तमश्चन्द्रकलावतंसः वधूसहायः सकलेष्टदाता भवच्यतौ श्रीगिरिभाग्यराशिः। सन्ध्यारम्भविजृम्भितं श्रुतशिरस्तानान्तराधिष्ठितं सप्रेमं भ्रमराभिराममसकृतं सद्वासनाशोभितम् भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतम् सेव्ये श्रीगिरिमल्लिकार्जुनमहालिङ्गं शिवालिङ्गितम्। यामूलं सचराचरस्य जगतः पुंसः पुराणी सखी व्यक्तात्मा परिपालनाय जगतामाप्तावतारावलिः। दुष्टध्वंस सदिष्टदानविधये नानासनाध्यासिनी श्रीशैलाग्रनिवासिनी भवतु मे श्रेयस्करी भ्रामरी। यत्तेजः परमाणुरेतदखिलं नानासुरन्नामभिः भूतं भावि भवच्चराचर जगद्दत्ते बहिश्चान्तरे। स साक्षात् भ्रमराम्बिका शिवसखी श्रीशैलवासोत्सुका दिश्यादाश्रितलोककल्पलतिका श्रेयांसि भूयांसि नः। शरणं तरुणेन्दुशेखर शरणं मे गिरिराजकन्यक। शरणं पुनरेव तावुभौ शरणं नान्यदुपैमि दैवतम्। शरणं तरुणेन्दुशेखर शरणं मे गिरिराजकन्यक। शरणं पुनरेव तावुभौ शरणं नान्यदुपैमि दैवतम्। उमाकान्ताय कान्ताय कामितार्थप्रदायिने श्रीगिरीशाय देवाय मल्लिनाथाय मङ्गलम्। उमाकान्ताय कान्ताय कामितार्थप्रदायिने श्रीगिरीशाय देवाय मल्लिनाथाय मङ्गलम्। सर्वमङ्गलरूपाय श्रीनगेन्द्रनिवासिने गङ्गाधराय नाथाय श्रीगिरीशाय मङ्गलम्। सर्वमङ्गलरूपाय श्रीनगेन्द्रनिवासिने गङ्गाधराय नाथाय श्रीगिरीशाय मङ्गलम्। सत्यानन्दस्वरूपाय नित्यानन्दविधायिने स्तुत्याय श्रुतिगम्याय श्रीगिरीशाय मङ्गलम्। सत्यानन्दस्वरूपाय नित्यानन्दविधायिने स्तुत्याय श्रुतिगम्याय श्रीगिरीशाय मङ्गलम्। मुक्तिप्रदाय मुख्याय भक्तानुग्रहकारिणे सुन्दरेशाय सौम्याय श्रीगिरीशाय मङ्गलम्। मुक्तिप्रदाय मुख्याय भक्तानुग्रहकारिणे सुन्दरेशाय सौम्याय श्रीगिरीशाय मङ्गलम्। गौरी मनोहर सुरासुरमौनिवृन्द संसेविताङ्घ्रियुगचन्द्रकलावतंस कैलासवास करुणाकर भक्तबन्धो श्रीशैलनाथ चरणं शरणं तवास्मि। गौरी मनोहर सुरासुरमौनिवृन्द संसेविताङ्घ्रियुगचन्द्रकलावतंस कैलासवास करुणाकर भक्तबन्धो श्रीशैलनाथ चरणं शरणं तवास्मि। भक्तार्तिहार भवबन्धविनाशकेश दिव्यापगाकलितकान्तजटाकलाप शेषाहिभूषवृषवाहन व्योमकेश श्रीशैलनाथ चरणं शरणं तवास्मि। भृङ्गीश सेवित गणेश कुमारतात मृत्युञ्जय त्रिपुरदानवभेदकारिन् पाणाभुपातमृगडामरुकत्रिशूल श्रीशैलवास चरणं शरणं तवास्मि। नागेन्द्रचर्मवसनाग्निरवीन्दुनेत्र नारायणी प्रिय महेश नगेश शम्भो मौनि प्रियाश्रित महाफलदोग्ररूप श्रीशैलवास चरणं शरणं तवास्मि। सर्वार्तिभञ्जन सदाशिवदानवारे पादप्रहारकलितोत्तममूर्धभाग यक्षेश सेवितपदाब्ज विभूतिदायिन् श्रीशैलवास चरणं शरणं तवास्मि। श्रीभ्रामरीश मदनान्तककृत्तिवास सर्पास्तिरुण्डकलितामलहारधारिन् भूतेश खण्डपरशो भवबन्धनाश। दासचरणं शरणं तवास्मि। सर्वागमस्तुतपवित्रचरित्रनाथ यज्ञप्रियप्रणतदेव गणोत्तमाङ्ग कल्पद्रुमप्रसवपूजितदिव्यपाद श्रीशैलवासचरणं शरणं तवास्मि। शम्भो गिरीश हर शूलधरान्धकारे श्रीशैलवास भ्रमराम्बिकया समेत श्रीपार्वती दयितसाक्षि गणाधिपेड्य श्रीशैलवासचरणं शरणं तवास्मि। श्रीशैलं शिखरेश्वरं गणपतिं श्रीहाटकेशं पुनः सारङ्गेश्वर बिन्दुतीर्थममलं घण्टार्कसिद्धेश्वरम् गङ्गां श्रीभ्रमराम्बिकां गिरिसुतामारामवीरेश्वरम् शङ्खं चक्रवराहतीर्थमहिषं श्रीशैलनाथं भजे। श्रीशैलं शिखरेश्वरं गणपतिं श्रीहाटकेशं पुनः सारङ्गेश्वर बिन्दुतीर्थममलं घण्टार्कसिद्धेश्वरम् गङ्गां श्रीभ्रमराम्बिकां गिरिसुतामारामवीरेश्वरम् शङ्खं चक्रवराहतीर्थमहिषं श्रीशैलनाथं भजे। रत्नैः कल्पितमानसं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदामोदाङ्कितं चन्दनम् जातीचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं गृह्यता। सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसम् भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितम् भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलम् वीणाभेरि मृदङ्गकाहलकलागीतं च नृत्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा ह्येतत् समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मा त्वं गिरिजामतिः सहचराः प्राणाः शरीरं गृहम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। करचरणकृतं वा कर्म वा काजयं वा श्रवणनयनजं वा मानसं व्यापराधम् विहितमविहितं वा सर्वमेतत् क्षमस्व शिव शिव करुणाब्धे श्रीमहादेव शम्भो। करचरणकृतं वा कर्म वा काजयं वा श्रवणनयनजं वा मानसं व्यापराधम् विहितमविहितं वा सर्वमेतत् क्षमस्व शिव शिव करुणाब्धे श्रीमहादेव शम्भो।